दशकं 33 अम्बरीषचरितम् वैवस्वदाख्यमनुपुत्रनभागजात नाभागनामक नरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृत महीदयितो विरेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृदा प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमधो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राध पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च स नृपेण परार्थिशीलो मन्दं जगाद यमुनां नियमान् विधास्यन् राज्ञाथ पारणमुहूर्त समाप्तिखेदाद् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदध दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजटो विततानकृत्याम् कृत्यां च ताम् असिधरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्चकम्बे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्जम् कः कालचक्रमधिलङ्घयति त्यपास्तः शर्वं ययौ स च भवन्तमवन्ततैव भूयो भवन्निलयमेत्य मुनिं नमन्दं प्रोजे भवानहमृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याह्यम्बरीष पदमेव भजेदि भूमन् तावत् समेत्य मुनिना स गृहीतपादो राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गदे मुनिरदा दखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रदीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषीं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।